नमस्कारः। ईपीजी पाठशालायां भवतां समेषां स्वागतम्। ज्योतिषशास्त्रमधिकृत्य अस्मिन् षोडशे पत्रे लघुपाराशरी इति ग्रन्थस्य चतुर्थपञ्चमपाठयोः अध्ययने भवतां समेषां स्वागतम्। मित्राणि, गतपाठे भवता केन्द्रत्रिकोणेशयोः सम्बन्धेन यः राजयोगः उत्पद्यते तस्य विषये विशदतया ज्ञानं लब्धम्। इदमपि भवता ज्ञातं यत् सम्बन्धोऽयं चतुर्विधः भवति। तदनु तयोः इतरैः प्रसक्तिवशात् यः दोषः तस्यापि ज्ञानम् अर्जितं। भवता इदमपि ज्ञातं यत् तयोः केन्द्रत्रिकोणेशयोः बलत्वम् अस्मिन् विषये अतिमहत्त्वाधायि, विशिष्य तयोः एकतरस्य केन्द्रस्य सबलत्वम् अति महत्त्वपूर्णं भवति अस्य राजयोगस्य उपलब्धतायै। सम्प्रति चतुर्थपाठेऽस्मिन् भवान् मारक आयुर्दाय विषययोः अध्ययनं करिष्यति। मित्राणि, आयुर्निर्णयः ज्योतिषशास्त्रस्य कठिनतमः समाह्वयः, यस्य ज्ञानम् आध्यात्मिकशक्तिमन्तरा अति दुष्करमेव। आयुष्यस्य निश्चितं निदानम् अति क्लिष्टतमम्, यतोहि तत्र बहवः विषयाः यथा मारकनिर्णयः, आयुर्दायनिर्णयः, अरिष्टविचारः, दशान्तरदशाविचारः इत्यादि समाधास्यन्ते, सूक्ष्मेक्षिकया विविच्यन्ते च। जातकस्य जननात् परं तस्य मृत्योः विचारः मातृपित्रोः कुण्डल्यनुसारेण क्रियते। तदनु तस्य यदि सोदराः स्युः तर्हि तेषामपि कुण्डल्याधारेण तस्य आयुष्यस्य निर्धारणं क्रियते। विवाहात् परं पत्न्याः अथवा पत्युः जन्मकुण्डलीम् आश्रित्यैव आयुषः निर्धारणं भवति। किञ्च यदा सन्ततयः भवन्ति तर्हि तेषां जन्मकुण्डलीम् आश्रित्य आयुष्यस्य निर्धारणं क्रियते इति कथनस्य अयम् अभिप्रायः यद् आयुर्निर्धारणमिति अयं विषयः अतीव श्रमसाध्यः, गभीरः, क्लिष्टतमश्च वर्तते। वस्तुतः आयुष्यस्य निर्धारणम् अन्योन्यस्य भाग्येन अन्वितमपि भवति। मृत्युकालज्ञानाय सर्वादौ आयुष्यस्य निर्धारणं भवति, यस्य ज्ञानम् अस्मिन् अध्याये क्रियत एव। तत्र आयुर्ज्ञानं कृत्वा ततः मारकयोरन्यतरस्य अथवा तत्सम्बन्धी अन्यग्रहाणां पापग्रहाणां दशान्तरदशायां मृत्योः विचारः विधेयः अथवा मृत्योः कालः निर्धारणीयः इति वक्तुं शक्यते। भवता इदं तु ज्ञातमेव यद् द्वितीयसप्तमेशौ मारकत्वेन अभिधीयेते। अत्र मनसि शङ्का जायते यत् तयोः द्वितीयसप्तमेशयोः कः अधिकः बलवत्तरः। किञ्च मारकस्थानयोः स्थिताः ग्रहाः किं मारकवद् व्यवहरन्ति वा न वा? अथ च अनेन सम्बद्धः महत्त्वपूर्णः प्रश्नः भवति यत् कस्य मारकस्य दशान्तरदशायां मृत्युः भविष्यति। इत्थं सकलं मारकसम्बन्धिविशदज्ञानम् अस्मिन् पाठे भवान् पठिष्यति। यद्यपि ज्योतिषसिद्धान्तानुसारेण आयुर्ज्ञानं विधाय कस्यचित् मारकस्य दशान्तरदशायां मृत्योः विचारः विधीयते, किन्तु कदाचित् किं भवति, जातकस्य जननात् अनन्तरमेव तस्य मृत्युः भवति। अर्थात् व्यवहारे कदाचित् शैशवावस्थायां, कदाचित् बाल्यावस्थायां, कदाचित् च किशोरावस्थायां कस्यचित् यदि मृत्युर्भवति, तस्मिन् समये यदि गणितागतायुर्दायविधिना आयुः न सम्पद्येत अथवा मारकस्य दशान्तरदशाकालः न पतेत्, तर्हि तस्मिन् समये मृत्युः किमर्थम् अभवत् इति अयमपि कश्चन प्रश्नः मनसि उदीयेत्। वस्तुतः तत्र कारणं बालारिष्टं भवति। वयसः 4 वर्षं यावत् मातृपित्रोः कर्मवशात्, ततः 8 वर्षं यावत् पितुः कर्मवशात्, ततः 12 वर्षाणि यावत्, नाम जन्मकालात् 12 वर्षाणि यावत् स्वस्य कर्मवशात्, एवं तदनन्तरं विविधयोगवशात् योगारिष्टं बालारिष्टं भवति। इत्थम् एवं वक्तुं शक्यते यत् मारकस्य निर्धारणं किञ्च आयुष्यनिर्धारणम् अतीव क्लिष्टतमं। तस्य विषये अस्मिन् अध्याये अस्माभिः विशदतया विवेचनं क्रियते। मारकनिर्णयः। मारयति इति मारकः।
इति व्युत्पत्त्या यः ग्रहः आयुर्नाशं करोति स एव मारकत्वेन अभिधीयते। कुण्डल्यां द्वितीयसप्तमेति द्वे स्थाने मारकस्थानरूपेण व्याचक्ष्येते। तयोः स्वामिनौ मुख्यतया मारकत्वेन प्रथितौ। कुण्डल्यां द्वयोः मारकयोः विद्यमानात् अयं प्रश्नः स्वाभाविक एव यत् तयोः कः मारणे हेतुः। मारकेषु भूत्वा किं प्रत्येकं ग्रहः समानमेव फलं कुरुते वा न वा? यदि न तर्हि तेषु कः प्रबलः मारकेशः? यदि मारकस्थानयोः अन्यतरेण उभाभ्यां सह वा एकैकः ग्रहः अथवा एकाधिकग्रहाः स्थितिदृष्ट्यादिसम्बन्धं स्थापयेयुः तर्हि तेऽपि मारकाः भविष्यन्ति वा न वा इति एतत् सर्वमत्र बिन्दुशः विस्तरेण विचार्यते। क्रमेऽस्मिन् सर्वादौ ग्रन्थोक्तमारकस्थानं विचार्यते। मारकस्थानम् अष्टमं ह्यायुषस्थानम् अष्टमादष्टमं च यत् तयोरपि व्यवस्थानं मारकस्थानमुच्यते इति। अष्टमम् अर्थात् जन्मलग्नात् अष्टमस्थानम्, आयुषः स्थानम् आयुः स्थानं हि अर्थात् निश्चयेन उच्यते। अष्टमात् अष्टमं यत् अर्थात् अष्टमात् यत् अष्टमम् अर्थात् बल साहस शौर्यादि हेतुभूतत्वात् अष्टमात् अष्टमं तृतीयस्थानं च तदपि आयुस्थानमिति संज्ञया व्यवह्रियते। तयोरपि अर्थात् अष्टम तृतीयस्थानयोः व्ययस्थानम् अर्थात् द्वादशस्थानं मारकस्थानमुच्यते। मारकस्थानम् इति नाम्ना अभिधीयते। मित्राणि, आयुषः व्ययम् अर्थात् जीवितावधेः नाशः मृत्युर्वा तस्य मृत्योः विचारः यस्मात् भावात् क्रियते स एव मारक इति। श्लोके ज्ञातं यत् आयुषः विचारः क्रमशः अष्टम तृतीयेति द्वयोः भावयोः भवति। तर्हि आयुर्व्ययस्य अर्थात् मृत्योर्विचारोऽपि स्थानद्वयादेव भविष्यति। इत्थं जन्मकुण्डल्यां क्रमशः सप्तमं द्वितीयं चेति द्वे मारकस्थाने विज्ञेये। तृतीयाष्टमभावौ यावत् बलिनौ तावत् जातकस्य आयुः एवं द्वितीयसप्तमभावौ यावत् बलिनौ तदनुसारेण तौ स्वदशान्तर्दशायां मारकौ भवेताम्। अत्र कुण्डल्यां मारकस्थाने प्रदर्श्यते मारकस्य बलनिर्णयः। यथा पूर्वमभिहितं यत् सामान्यतः कुण्डल्यां द्वौ मारकेषु भवतः, किन्तु अयं प्रश्नः यत् तयोः कः बलवत्तरः अर्थात् तेषु कः वास्तविकरूपेण जातकं मारयति तदुत्तरयति ग्रन्थकारः। तत्राप्याद्यव्ययस्थानात् द्वितीयं बलवत्तरं तदीशितुस्तत्र गताः पापिनस्तेन संयुताः। तत्रापि अर्थात् तयोः मारकस्थानयोर्मध्ये आद्यव्ययस्थानात् अर्थात् लग्नात् सप्तमस्थानम् आद्यं मारकस्थानं तस्मात् द्वितीयम् अर्थात् तृतीयस्थानस्य आयुर्भावस्य व्ययत्वेन लग्नात् द्वितीयस्थानं मारके बलवत्तरं तदीशितुः तत्र गताः पापिनः मारकस्थानयोः स्थिताः पापग्रहाः मारकेशेन युताः अर्थात् संबद्धाः ये पापिनः ते मारकत्वेन फलं यच्छन्ति। अत्र क आद्यः कः द्वितीयः इति विचिकित्सा भवति। प्रसङ्गेऽस्मिन् व्याख्याकर्तृषु मतवैभिन्यमपि दृश्यते। श्लोकांशस्य व्याख्यायां केचन सीतारामझा प्रभृतयः वदन्ति यत् द्वितीयस्थानं सप्तमस्थानात् मारकदृष्ट्या बलीभवति। अर्थात् यदि सप्तमं शुभं किन्तु द्वितीयम् अशुभं स्यात् तर्हि मारकप्रसङ्गे अशुभमेव अधिकमनुभूयते। एवं यदि सप्तमम् अशुभं द्वितीयं शुभं भवेत् तर्हि शुभमेव फलम् अनुभूयते समधिकतरम्। किन्तु कमलाकरशुक्लः स्वव्याख्यायां प्रतीपं वक्ति। तन्मते द्वितीयस्थानात् सप्तमस्थानं बलीभवति। यतो हि केन्द्राधिपत्यदोषस्तु इत्यनेन सप्तमस्थानस्यैव पुष्टिर्भवति मारकत्वेन। अन्यदपि द्विराशिपतित्वात् यो द्वितीयेषु भवति तस्यैव कस्यचित् अन्यस्थानस्वामित्वात् अन्यस्थानजन्यं साहचर्यवशात् अपि फलदातृत्वात् अपि द्वितीयात् सप्तमं बलवत्तरं जायते इति। विनायकशास्त्रिणः मतेपि सप्तमेशः द्वितीयात् बलीमारकेषु भवति। यदि गुरुः शुक्रो वा सप्तमेशः स्यात् तर्हि तौ प्रबलौ मारकेषु भवेताम्। तत्रापि यदि मारकेषु भूत्वा तौ मारकस्थानयोः तिष्ठेतां तर्हि तयोः विशिष्टमारकत्वम् अवबोध्यम्। अर्थात् गुरुशुक्रौ केन्द्राधिपौ मारकौ वा भवतः तर्हि सर्वाधिकम् अशुभत्वं जनयतः। इत्थं सप्तमेशत्वात् प्रबलतमः मारकः गुरुः तस्मात् अल्पबली मारकः शुक्रः भवति। तदपेक्षया बुधः अल्पं दोषम् उत्पादयति।
तथा चंद्रः केन्द्रेशो मारकेशो वा भूत्वा गुरु शुक्र बुधानामपेक्षया सर्वाल्पं दोषं जनयति। इयं स्थितिः प्रायः सप्तम भावस्यैव मारकत्ववशात् विज्ञेया। अत्र प्रसंगवशात् द्वितीय भावस्यापि मारकत्वं विचारणीयम्। वस्तुतः ग्रन्थस्य अध्ययनेन इदं वक्तुं शक्यते यत् यद्यपि क्रूरग्रहाणां सप्तमभावाधिपत्यात् केन्द्राधिपत्यात् तदुत्पन्नमारकेशत्वदोषः तेभ्यः क्रूरग्रहेभ्यः न तथा स्यात् यथा शुभग्रहेभ्यः भवेत्, तथापि द्वितीयभावस्य आधिपत्याज्जायमानमारकेशत्वदोषस्तु क्रूरग्रहेभ्यः न इति क्वापि ग्रन्थकारमतं नावलोक्यते। अर्थात् द्वितीयभावजन्यमारकेशत्वदोषस्तु सर्वेभ्यः शुभाशुभग्रहेभ्यः समानमेव भवेत्। अतः निष्कर्षतः इदं वक्तव्यं यत् गुरुशुक्रयोः केन्द्राधिपत्यदोषवशात् मारकेशत्वदोषस्तु प्रबलः भवत्येव, किन्तु तेन सह तयोः द्वितीयभावाधिपत्यादपि मारकदोषः निश्चप्रचमेव। इत्थं गुरुशुक्रयोः द्वितीयेषु भूत्वा सप्तमे द्वितीये वा स्थितिः नूनमेव प्रबलं मारकत्वं जनयति। रविचन्द्रौ हित्वा अन्ये सर्वे मारकाः भवन्ति। षट् अष्टम द्वादश भावेषु स्थितौ राहुकेतु अपि मारकत्वेन गण्येते। तदीशितुः इत्यत्र तत्पदेन केचन द्वितीयेशस्य ग्रहणं कुर्वन्ति। पराशरः तत् इति पदेन उभयोः द्वितीयसप्तमेशयोः यः बली तस्य ग्रहणं करोति। अस्यां स्थितौ तत् इत्यनेन कस्य ग्रहणं कर्तव्यम् इति जिज्ञासिते सति उच्यते यत् यतो हि ग्रन्थकारेण स्वतः मारकत्वेन द्वयोः भावाधिपयोः ग्रहणं क्रियते, अतः तत् इत्यनेन उभयोरेव ग्रहणं कार्यम्। पापिना इति पदं व्याख्यायता विनायकशास्त्रिणा नीचस्थ अस्तंगत पापयुक्त पापाक्रांत शत्रुक्षेत्रस्थग्रहाणां पापत्वेन ग्रहणं व्यधायि, किन्तु ग्रन्थकारेण तु त्रिषडायेशादीनामेव पापत्वं स्वीकृतम्। मारकप्रसंगे मारकस्थाने अर्थात् द्वितीय सप्तम भावौ मारकेश संबद्ध पापग्रहा एव पापिन एते मुख्यतया मारकाः। एतेषु मारकेशौ प्रबलतमौ स्यात्ताम्। तस्मात् अल्पबली मारकभावयोः युतः ग्रहः भवेत्, ततः अल्पबली मारकेशाभ्यां सह युतः ग्रहः इति एवम् अवगन्तव्यम्। आयुष्यविचारः। कस्य मारकेशस्य दशान्तर्दशायां मृत्युर्भविष्यति इत्यस्य पूर्णज्ञानं तु तदैव जातु सम्भावी यदा ततः प्राक् जातकस्य आयुषः विचारः सम्पद्येत्। ज्योतिषग्रन्थेषु जीवितावधिमाश्रित्य अल्पायुः, मध्यमायुः, दीर्घायुश्च इति आयुषः त्रिविधं वर्गीकरणं कृतम्। तत्र 32 वर्षावधिकम् अल्पायुः, 70 वर्षाणि यावत् मध्यमायुः एवं ततोधिकं दीर्घायुः इति शास्त्रकाराणां मतम्। लग्न अष्टमेषाभ्यां, लग्न शनीभ्यां, चन्द्रशनीभ्यां वा लग्न होरालग्नाभ्यां चेति त्रिधा आदौ आयुः कालः निर्धारणीयः। आयुर्निर्णयं कृत्वा यस्मिन् वर्गे तस्य समाप्तिः प्रतीयते तस्मिन् वर्गे कस्य मारकेशस्य मारकस्थ पापिनः मारकेश संबद्ध पापिनः दशायां वा मृत्युर्भविष्यति इति विचारो विधेयः। अतः अत्र आयुर्विचारः किञ्चित् प्रस्तूयते। त्रिविधश्चायुषां योगः स्वल्पायुर्मध्यमुत्तमं 32 पूर्वमल्पं तु तदूर्ध्वं मध्यमं भवेत् आसप्ततेस्तदूर्ध्वं तु दीर्घायुरिति सम्मतम् उत्तमायुष्यतादूर्ध्वं मुनीशाः सन्ति तद्विदः इति। अर्थात् आयुः त्रिविधं स्वल्पायुः, मध्यमायुः, पूर्णायुः इति। 32 वर्षाणि यावत् अल्पायुः, ततः 70 वर्षाणि यावत् मध्यमायुः, ततः अनन्तरं दीर्घायुः, एवं 100 वर्षादनन्तरं तत्परम् उत्तमायुः इति कथ्यते। यदि जातकः अल्पायुर्विद्यते तर्हि तदायुषि यदा मारकेशस्य मारकस्थानयुतस्य पापिनः त्रिषडायेशस्य मारकेशसम्बन्धि ग्रहस्य वा दशा आगच्छेत् तर्हि अवश्यमेव मृत्युर्वक्तव्यः। सम्प्रति जैमिनिसूत्राधारेण आयुर्विचारः प्रस्तूयते। जैमिनिमहर्षिणा स्वकीये ज्योतिषग्रन्थे सूत्ररूपेण ज्योतिषसिद्धान्तानाम् उपस्थापनं कटपयादिसङ्ख्याबोधकनियमानाश्रित्य अकारि। जैमिनिना प्रोक्तानि आयुर्निर्धारणसूत्राणि सारल्यात् फलवत्वाच्च अतिप्रसिद्धानि वर्तन्ते। तदत्र बिन्दुश उपस्थाप्यते। दीर्घायुः
प्रथमयोरुत्तरं दीर्घम् इति सूत्रानुसारेण चरराश्योः यदि लग्नाष्टमेषु भवतः तर्हि जातकः दीर्घायुः, अथवा स्थिरद्विस्वभावयोर्वा लग्नाष्टमेषौ स्याताम्, अर्थात् लग्नेशः स्थिरराशौ अष्टमेशः द्विस्वभावे अथवा लग्नेशः द्विस्वभावे अष्टमेशः स्थिरे च स्याताम्, तर्हि दीर्घमायुः विज्ञेयः। मध्यमायुः प्रथमद्वितीययोरन्त्ययोर्वा इति सूत्रानुसारेण चरस्थिरयोः यदि लग्नाष्टमेशौ भवेताम्, अर्थात् लग्नेशः चरे अष्टमेशश्च स्थिरे वा अष्टमेशः चरे लग्नेशः स्थिरे, तर्हि मध्यमायुः भवेत्। अथवा द्विस्वभावयोः वा लग्नाष्टमेशौ यदि भवेताम्, तर्हि मध्यमायुः वक्तव्यः। अल्पायुः मध्यायोराद्यन्तयोर्वा हीनमिति। अनेन सूत्रानुसारेण स्थिरयोर्यदि लग्नाष्टमेशौ भवतः तदा अल्पायुः, अर्थात लग्नेशः अष्टमेशश्च यदि स्थिरराशौ स्याताम्, अथवा लग्नेशः चरे अष्टमेशः द्विस्वभावे स्यात्, अथवा लग्नेशः द्विस्वभावे अष्टमेशः चरराशौ स्यात्, तर्हि अल्पायुः भवति। यथा पूर्वोक्तनियमैः लग्नेश अष्टमेशाभ्याम् आयुर्ज्ञानं कृतं, तथैव लग्नेश शनीभ्यां चन्द्रशनीभ्यां वा एवं लग्नेश होरालग्नेशाभ्याम् आयुषः ज्ञानं कृत्वा ततः निष्कर्षरूपेण आयुषः निर्धारणं करणीयम्। मारककालनिर्णयः। मारककालस्य निर्णयार्थं ग्रन्थकारेण उच्यते तेषां दशाविपाकेषु सम्भवे निधनं नृणां तेषामसम्भवे साक्षात् व्ययाधीशदशास्वपि इति। अर्थात् मारकेशाभ्यां युता नाम सम्बद्धाः ये पापिनः तेषां पापग्रहाणां दशाविपाकेषु अर्थात् दशादिषु नृणां जातकानां निधनं सम्भवेत्। अतेषाम् असम्भवे अर्थात् मारकेश सम्बद्ध पापग्रहाणां दशाकाले यदि मृत्युर्न भवेत्, तर्हि साक्षात् व्ययाधीशदशास्वपि, अर्थात् लग्नात् यः व्ययेशः तस्य दशायां मृत्युर्वक्तव्यः। मारकेशस्य दशान्तर्दशायाम् उत मारके यः पापग्रहः स्यात् तस्य दशायाम्, अथवा मारकेशेन सह यः पापी ग्रहः तस्य दशान्तर्दशायां प्राणिनं मरणं भवति। असम्भवे सति अर्थात् यदि मारके कोऽपि पापग्रहः न स्यात्, मारकेशेन सह यदि कोऽपि पापग्रहः न भवेत्, तर्हि लग्नात् यः व्ययेशः तस्य दशायां मरणं वाच्यम्। अग्रे उच्यते अलाभे पुनरेतेषां सम्बन्धेन व्ययेशितुः क्वचित् शुभानां च दशा स्वष्टमेश दशासु च केवलानां च पापानां दशासु निधनं क्वचित् कल्पनीयं बुधैर्नृणां मारकाणाम दर्शने इति। अर्थात् मारकग्रहाणां दशायां यदि मृत्युर्न भवेत्, तर्हि कुण्डल्यां यः बली पापग्रहः तस्य दशायां मृत्युर्विज्ञेयः। व्ययाधिपस्य दशायां यदि मृत्युः न सम्भवेत्, तर्हि तेन सम्बद्धानां पापग्रहाणां दशायां मरणं वक्तव्यम्। किन्तु यदि व्ययाधिपस्य पापग्रहाणां न अपितु शुभग्रहाणां सम्बन्धः भवेत्, तर्हि तेषां शुभग्रहाणामपि दशान्तर्दशायां मृत्युः अवगन्तव्यः। यदि व्ययाधिपेन सह कस्यचिदपि ग्रहस्य सम्बन्धः न स्यात्, तर्हि लग्नात् यः अष्टमेशः अथवा लग्नात् यः तृतीयेशः तस्य दशायां मृत्युयोगो भवेत्। मारकग्रहाणां दशायां यदि मृत्युर्न भवेत्, तर्हि कुण्डल्यां यः बलीपापग्रहः तं मारकत्वेन परिकल्प्य तस्य दशायां मृत्योः सम्भावना कार्या। अत एव उक्तं बुधैः मारकाणाम् अदर्शने कल्पनीयम्, अर्थात् मारकस्य कल्पना विधेया। यदि कोऽपि ग्रहः मारकत्वेन न प्रतीयते, तर्हि यः पापग्रहः तमेव मारकत्वेन संकल्प्य सुविचार्य तर्हि तस्य दशायां मृत्युः वक्तव्यः इति। तथा हि उच्यते मारकस्य दशाकाले मारकस्थस्य पापिनः पाके पापयुजां पाके सम्भवे निधनं भवेत् असम्भवे व्ययाधीशदशायां मरणं नृणाम् अभावे व्ययभावेश सम्बन्धिग्रहभुक्तिषु तदभावेष्टमेशस्य दशायां निधनं पुनः एतद्दशान्तर्भुक्त्यादौ विचार्यैव मृतिं वदेत् इति। इदं पूर्वमेव अधीतं यत् मारकयोः द्वितीयसप्तमेशयोर्मध्ये द्वितीयेशः बलवत्तरः। एतौ यदि मारकस्थानगतौ स्यातां तर्हि जातकस्य निधनम् एतयोः मूलदशायां भवति। यदि एतादृशः योगः न उत्पद्येत, तर्हि व्ययाधीशस्य महादशायां जातकस्य मरणं भवति।
यदि तस्मिन् समये व्ययेशस्य दशा न पतेत् तर्हि मारकेश संबद्धानां व्ययेश संबद्धानां वा ग्रहाणां दशादिषु निधनं विभाव्यम्। यदि द्वितीयेश सप्तमेश द्वादशेशानां दशा न लभ्येत अथवा एते मारकगुणसम्पन्नाः न भवेयुः तर्हि कदाचित् शुभग्रहस्य अष्टमेशस्य वा दशायां निधनं भवेत्। यथा केवलं त्रिकोणेशः राजयोगजनने अक्षमः भवति तथैव केवलं मारकेशोऽपि निधनप्रदो न भवितुमर्हति, अपि तु अरिष्टफलजनक एव। अर्थात् मारकस्य इतरपापग्रहसम्बन्धजनकत्वमेव निधनकर्तृत्वम्। यथा कारकप्रसङ्गे द्वयोः ग्रहयोः सहवाससम्बन्धः प्रथमश्रेण्याः एवं अन्योन्यदृष्टिसम्बन्धः द्वितीयश्रेण्याः भवति तथैव मारकफलदातृत्वप्रसङ्गेऽपि मारकेशस्य स्वस्थाने स्थित्वा पापग्रहैः सम्बन्धः प्रथमश्रेण्याः मारकसम्बन्धः तथा इतरसम्बन्धः अवरश्रेण्याः विज्ञेयः। उदाहरणार्थं मिथुनलग्नस्य कुण्डल्यां यदि सप्तमेशः गुरुः शनिना मंगलेन सूर्येण वा युतः सन् सप्तमस्थो भवेत् तर्हि गुरोः दशायां शनेः अन्तर्दशायाम् अथवा सूर्यस्य अन्तर्दशायां निधनं भवितुमर्हति। आयुषः प्रसङ्गे आयुकारक मारकेशयोः सम्बन्धः न शुभप्रदः। मिथुनलग्ने आयुकारकः शनिः वर्तते तथा मारकेशः गुरुः भवति, यतोहि अयं सप्तमेशः। अतः अस्यां स्थितौ गुरोः महादशायां शनेः अन्तर्दशा प्रबलमारिणी अवबोध्या। मारकप्रसङ्गे शनेः वैशिष्ट्यम्। ग्रन्थेऽस्मिन् शनेः विषये किमपि विशिष्टं कथितमस्ति। तद्यथा मारकैः सह सम्बन्धात् निहन्ता पापकृच्छनिः अतिक्रम्येतरान् सर्वान् भवत्येव न संशयः इति। पापकृच्छनिः पापी शनि यदि मारकैः सह सम्बन्धात् अर्थात मारकग्रहैः सह सम्बन्धं कुर्यात् तर्हि तत्सम्बन्धवशात् अतिक्रम्येतरान् सर्वान् ग्रन्थोक्तकुण्डलीस्थमारकान् अतिक्राम्य भवत्येव संशयः मारकः भवति इत्यत्र सन्देहो नास्ति। अत्र पापकृत् इत्यस्य अर्थः ग्रन्थोक्तदिशैव ग्राह्यः। ग्रन्थेऽस्मिन् त्रिषडायाधीशत्वात् अष्टमेशत्वाच्च मारकेशेन सह उपविष्टस्य ग्रहस्य पापी इति संज्ञा कृता अस्ति। एतेन पापिनः सम्बन्धवशात् यदि कारकाः स्युः तर्हि सम्बद्धग्रहाणाम् अन्तर्दशायाम् एते योगज शुभफलं ददति। तथैव शनिना अपि शुभमारकेशेन योगजसम्बन्धं विधाय कारकत्वेन मारकेशान्तर्दशायां शुभफलं देयम्, किन्तु न तथा भवति। पापी शनिः येन केनापि मारकेशेन सह सम्बन्धं संस्थाप्य स्वदशायां मारकेशान्तर्दशायां मारयत्येव। अतः ग्रन्थकारेण पृथक्तया शनेः प्रकृतिं मनसि निधाय श्लोकेऽस्मिन् नियमः प्रदत्तः यत् पापी शनिः स्वसहवासिनं मारकेशं पृष्ठे कृत्वा स्वतः एव मारकेशो भवति। अर्थात् मारकेन असम्बद्धः पापकारकः शनिरपि सामान्यतया मारक एव भवति। तथा हि उच्यते शनिस्तु यम एवातो विख्यातो मारकः पुनः अन्यमारकसम्बन्धात् प्राबल्यं तस्य संस्फुटम् इति। अर्थात् शनिस्तु स्वयं यमः वर्तते, अतः स्वभावादेव अयं मारको भवति। तत्रापि यद्ययं त्रिषडायाधिपत्यात् पापकारकः स्यात् तर्हि तु प्रबलमारको भवेत्। एतादृशः पापी शनिः प्रबलः मारकः भविष्यत्येव इत्यत्र नास्ति संशीति लेशः। अनेन नियमेन मिथुनलग्नस्य कुण्डल्यां यदि सप्तमेशस्य गुरोः पापयुक्तशनिना सह युतिर्भवेत् तर्हि शनिः बृहस्पतेः महादशायां फलम् अदत्वा स्वस्य दशायां गुरोः अन्तर्दशायां निधनफलं ददाति। वस्तुतः कन्यालग्ने सप्तमस्थगुरुशन्योः गुरुमङ्गलयोर्वा योगवशात् मारकदशाकालः निर्णयः। कन्यालग्ने यदि सप्तमस्थगुरुशन्योः सम्बन्धवशात् योगः जनयेत् तर्हि योगाध्यायोक्तनियमात् शनिदशायां गुर्वन्तरे शुभफलावाप्तिर्भवितव्या, किन्तु योगकारकफलेन सह मारकफलमपि विन्दति जातकः। अस्यां स्थितौ शनेः महादशायां गुरोः अन्तर्दशायाम् आरम्भे राजयोगजन्यं शुभफलं तदनु मारकजन्यम् अशुभफलम् आप्नोति जातकः।
तथा हि ग्रन्थकारः आरम्भो राजयोगस्य भवेन्मारकभुक्तिषु प्रथयन्ति तमारभ्य क्रमशः पापभुक्तयः इति। अथ च यदि पापसम्बद्धशनिः पापी शनिर्वा मारकेशेन यथा कन्यालग्ने गुरुणा सह सम्बन्धं स्थापयेत् तर्हि शनिमहादशायां मारकेशान्तर्दशायां मारकेशसम्बद्धपापग्रहस्य अन्तर्दशायां वा निधनं भवेत्। वृश्चिकलग्नस्य कुण्डल्यामपि शनिः तृतीयचतुर्थेशः एवं गुरुस्तु द्वितीयपञ्चमेशः भवति। अत्र केन्द्रत्रिकोणेश वशात् यदि उभावपि सम्बन्धं कुरुतः तर्हि योगजफलम् अनुभवेत् जातकः, किन्तु शनिदशायां गुर्वन्तरदशायां मारकफलानामेव प्राधान्यं भविष्यति। निष्कर्षतः कारकयोगं जनयन् कोऽपि ग्रहः यदि मारको भवेत् तर्हि तस्य भुक्तिः अर्थात् अन्तर्दशा मारकफलोत्पादिका भवति, यस्याम् अन्तिमे कालखण्डे मारकफलमश्नोति जातकः। किञ्च शनिविषये एतद् भिन्नमेव। पापिः शनिः तु येन केनापि मारकेशेन सह सम्बन्धं संस्थाप्य स्वदशायां मारकेशान्तर्दशायां मारयत्येव इत्यत्र नास्ति काचित् विप्रतिपत्तिः। इत्थं निष्कर्षरूपेण एवं वक्तुं शक्यते यत् कर्ककुम्भलग्नयोः कुण्डल्यां मारकेशः मारको न भवति, अतः उभयोः कुण्डल्योः द्वादशेशः मारको भवति। अस्यां स्थितौ द्वादशेशः द्वादशे स्यात् अथवा पापयुक्तो भवेत्। द्वादशेशस्य दशायां मृत्युर्भविष्यति। किञ्च यदि अयं द्वादशेश एकाकी स्यात् तर्हि स्वान्तर्दशायामेव मारयति। यदि सप्तमेश द्वितीयेशयोः दशा जन्मकालात् प्रागेव सम्पद्येत अथवा उभयोः दशा सकुशलमेव निर्गच्छेत् तर्हि तत्र द्वादशेश एव मारकैशत्वेन अवगन्तव्यः। तृतीयं तावत् यदि जन्मकालात् प्रागेव मारकेशद्वादशेशदशा सम्पद्येत तर्हि अष्टमेशस्य दशायां निधनं वाच्यं। चतुर्थं तावत् द्वयोः मारकेशयोः यदि मिथः सम्बन्धो भवेत् तर्हि तयोः परस्परदशान्तर्दशायां निधनं वक्तव्यं। पंचमं कदाचित् मारकेश द्वादशेश अष्टमेशैः सह सम्बद्ध पापग्रहस्य ग्रहाणां वा दशायामपि निधनं भवति। षष्ठं मारकेशः यदि मारके न स्यात् किन्तु पापयुक्तो भवेत् तर्हि अरष्टप्रदः भवति। एवं यदि स्वयं पापी स्यात् तर्हि मारकोऽपि भवितुमर्हति। यथा सिंहलग्नस्य कुण्डल्यां बुधः एवं कुम्भलग्नस्य कुण्डल्यां गुरुः मारकः भवति। सप्तमं मारकेशयोः दशान्तर्दशायां यदि गोचरवशात् शनेः सार्धसप्तवर्षात्मकचक्रं प्रवर्तते, हिन्दीभाषायां 7.5 इति उच्यते, तर्हि जातकस्य निधनं सम्भवेत्। अध्यायान्ते मारककालस्य यदि बिन्दुशः उपस्थापनं क्रियते चेत् इदं वक्तुं शक्यते यत् मुख्यतः एतेषु कालेष्वन्यतमे मृतिर्वाच्या, अर्थात् एते मारकाः भवितुमर्हन्ति येषां दशान्तर्दशायां मृत्युर्भवितुमर्हति। प्रथमं मारकेशयोः यः बली तयोरेकतरस्य दशायाम् अन्यस्य विदशायां, द्वितीयं मारकस्थपापीग्रहस्य दशायां, तृतीयं मारकेन सम्बद्धग्रहस्य दशायां, चतुर्थं जन्मलग्नात् यः व्ययेशः तस्य दशायां, पंचमं व्ययेशसम्बद्धग्रहस्य दशायां, षष्ठम् अष्टमेशस्य दशायाम्, एवं सप्तमं मारकसम्बद्धस्य शनेः दशायाम् इति। एतावता भवता मारकविषये आयुष्यनिर्धारणविषये च ज्ञानं लब्धम्। अथ विषयसङ्ग्रहः। मित्राणि, एतावता भवता पाठेऽस्मिन् ज्ञातं यत् आयुष्यनिर्धारणम् अतिक्लिष्टतमम्, यतोहि तत्र बहवः कारकाः सन्ति। प्रथमं तावत् मारकस्य निर्धारणं कर्तव्यं, तदनन्तरं तेषु ग्रहेषु यः प्रबलः मारकः तस्य दशायां मृत्युर्भविष्यति वा अन्तर्दशायां मृत्युर्भविष्यति। किञ्च यावन्तः मारकेशाः तेषु यस्य यस्य दशा अन्तर्दशा सकुशलत्वेन यदि प्रवर्तेत निर्गच्छेत् तर्हि पुनः कस्य दशायां मृत्युर्भवेत्। नाम आहत्य मारकेशेषु कः प्रबलः मारकेशः। भवता इदमपि ज्ञातं यत् द्वितीयसप्तमभावौ मारकभावौ, अतः तयोः स्वामिनौ मारकेशौ। तत्र द्वितीयसप्तमेशयोः मारकेशयोः बलवत्तरः भवति द्वितीयेशः, तर्हि तयोः प्रबलः मारकः द्वितीयेशः एव। अनेन द्वितीयेशस्य दशायां
सप्तमेशस्य अन्तर्दशायां वा मृत्युर्भवितुमर्हति। यदि तयोः मृत्युः न स्यात् तर्हि मारकस्थपापीग्रहस्य दशायामपि मृत्युः स्यात्। यदि मारकस्थपापीग्रहस्य दशायामपि मृत्युर्न भवेत् तर्हि मारकेशेन यः सम्बद्धः पापीग्रहः तस्य दशायां विदशायां वा मृत्युः भवितुमर्हति। यदि तत्रापि मृत्युः न भवेत् तर्हि व्ययेशस्य अथवा व्ययेशेन सम्बद्धः यः पापग्रहः तस्य दशायां विदशायां वा मृत्युः भवति, अर्थात् असौ मारकत्वेन विज्ञेयः। यदि अस्यापि दशा निर्गच्छेत् अथवा अयमपि प्रबलमारकत्वेन न स्यात् तर्हि अष्टमेशस्य दशायां मृत्युः भवति, अर्थात् अष्टमेशः मारकः भवेत्। एतदतिरिच्य इदमपि भवता ज्ञातं यत् पापी शनिः यदि मारकेशेन सह सम्बन्धं करोति तर्हि सः प्रबलः मारकः भवति। अस्यां स्थितौ अयं शनिः सर्वान् मारकेशादीन् अतिक्रान्त्वा स्वस्य दशान्तर्दशायाम् अवश्यमेव मृत्युं प्रयच्छति। अन्यथा तु यदि कश्चन मारकेशः राजयोगमपि कुर्यात्, नाम मारकेशः केन्द्रेशः अथवा त्रिकोणेशः भवेत् एवं अपरः येन सह सम्बन्धं विधास्यति सोऽपि केन्द्रेशः अथवा त्रिकोणेशः भवेत्। अस्यां स्थितौ किं भवति? योगाध्यायोक्त राजयोग उत्पद्यते। अत्र अयं प्रश्नः यत् किं राजयोगस्य फलं भवेत् अथवा मारकस्य फलं भवेत्। तर्हि तत्र उच्यते यत् आरम्भे तु राजयोगस्य फलं भविष्यति, किन्तु दशायाः अन्तर्दशायाः वा अन्तिमखण्डे मारकस्य फलमपि प्रददाति अयं मारकेशः। किन्तु शनेः विषये यथा पूर्वं विहितम् एतादृशं फलं न लभ्यते। शनिस्तु स्वान्तर्दशायां मारयत्येव इति एवं रीत्या मारकविषये अस्मिन् अध्याये भवता सम्पूर्णतया ज्ञानं लब्धम् इति शं धन्यवादः।